Now we will move on to the inaugural address by Professor Sripada Subramanian ji. Just a brief introduction. Professor Sripada Subramanian ji had worked in Telugu University, Hyderabad in different capacities as a professor of Samskrita, as HOD, Dean, Director, Registrar, and then retired. His total teaching service is 40 years. He has also worked as Director HOD for the Government Institute, Oriental Manuscripts Library and Research Institute, Hyderabad, on deputation for 5 years. He had studied Nyaya Shastra, Vyakarana Shastra, and Advaita Vedanta under Guru Brahmashri Goda Subramanya Shastrival from Kanchipuram. Sripada ji got recognition as Shastra Pandita in the traditional Peetams like Sri Sringeri Sharda Peetam, Sri Kanchi Kamakoti Peetam, Sri Raghavendra Swami Matha, Mantralayam, etc. He has been awarded with various awards and recognitions such as Shastra Nidhi, Shastra Acharya, Pandita Ratnam, Shastra Bhushana, Advaita Siddhi Ratnakara, Vyakarana Shastra Visharada, Vyakarana Bhaskara, and many others by various traditional Peetams and Mathas. He was also awarded Mahamahopadhyaya from Central University, Central Sanskrit University, Tirupati in 2020. We are very fortunate to have you, sir, today as the chief guest to deliver the inaugural lecture. Please go ahead and start your session. You need to unmute yourself. श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्रुति स्मृति पुराणानाम् आलयं करुणालयं नमामि भगवत्पाद शंकरं लोकशंकरं शंकरं शंकराचार्यं केशवं बादरायणं सूत्र भाष्य कृतौ वंदे भगवन्तौ पुनः पुनः। First of all, let me speak a few words in English. Later, I will start my lecture in Sanskrit. I am very fortunate to be associated with all of you, and I am also privileged for having this opportunity from a great institution, Indica Advaita Academy. Let me congratulate all of you for arranging such a excellent program on the birthday Utsava of Sri Shankara Bhagavad-pada. This is the great festival throughout the India, and it is also a very good thing that you arranged Anugraha Bhashanams of various Pethas, and I am thankful to all of you for giving me this great opportunity to speak a few words on Shankara Bhagavad-pada, especially on this auspicious day, Shankara Jayanti. प्रथमतः अहं भवतां सर्वेषां कृतज्ञतापूर्वक नमस्कारान् समर्पयामि, यतः भवद्भिः अयं महान् अवकाशः प्रदत्तः अस्मिन् पवित्रदिने शङ्कराचार्याणाम् उपरि किञ्चित् भाषितुम् अवकाशः प्रकल्पितः भवद्भिः। अयं महान् उत्सवः सम्पूर्णे भारतदेशे अद्य प्रचाल्यते
निरुह्यते। अद्य अत्यन्तं पुण्यदिनं सर्वस्यापि भारतीयस्य अद्य पुण्यदिनं। शङ्करभगवत्पादानाम् ईदृशं वैशिष्ट्यमस्ति। यदि अष्टमशताब्दे कालट्यां शङ्करभगवत्पादाः यदि जन्म न प्राप्तवन्तः यदि, तर्हि भारतदेशे अद्य परिस्थितिः तत्रापि सनातनधर्मस्य वैदिकसंस्कृतेश्च परिस्थितिः कीदृशी स्यादिति एकवारम् अस्माभिः आलोचनीयम्। अत्यन्तं भयङ्कररूपेण परिस्थितिः परिणता स्यात्। यद्यपि अस्माकं पूर्वजैः भारतीय संस्कृतिः, वैदिकसंस्कृतिः, सनातनधर्मः एते सर्वे परिपालिताः, स्थापिताः, परन्तु अनन्तरकाले बहवः नास्तिकाः तत्रापि ये वेदप्रामाण्यं नाङ्गीकुर्वन्ति तादृशाः नास्तिकाः, वैतड्डिकाः भारतदेशम् आगत्य स्वीय नास्तिकवादं प्रसारयितुं प्रचारयितुं च महान् यत्नः तैः कृतः। अष्टमशताब्दे आरम्भे शङ्करभगवत्पादाः साक्षात् शिवस्वरूपाः मानुषं जन्म स्वीकृतवन्तः, धर्मप्रचारं कृतवन्तः, नास्तिकवादं निराकृतवन्तः, सनातनधर्मं स्थापितवन्तः, वैदिकसंस्कृतिं रक्षितवन्तः। अत एव तेषां भाष्येषु बौद्धादि नास्तिकवादिनां मतानि खण्डितानि दृश्यन्ते। तत्र न्यायशास्त्रे यदा प्रथमशताब्दे गौतम ऋषिः आविर्भूतः तत आरभ्य वैदिकसंस्कृतिपरिरक्षणम् आरब्धम्। पश्यन्तु, तत्र न्यायदर्शने एकं सूत्रमस्ति, तदप्रामाण्यम् अनृत व्याघात पुनरुक्त दोषेभ्यः इति। तदप्रामाण्यं नाम वेदाः प्रमाणम्, वेदानां प्रामाण्यं नास्ति। कुतः? एते दोषाः सन्ति, अनृतदोषः, व्याघातदोषः, पुनरुक्तदोषः, एते दोषाः सन्ति। यदि ईदृशदोषाः यदि स्युः तर्हि तत् प्रमाणं कथं भवितुमर्हति? अतः वेदेषु वेदाः असत्यभाषिणः इति ते वदन्ति, अनृतवादिनः इति। किञ्चित् उदाहरणं वदामि। भोः, कैश्चित् पुत्रकामेष्टियागः कृतः, परन्तु पुत्रः न लब्धः। सर्वत्र पुत्रः लब्धः इति दृश्यते वा? नास्ति। अतः अनृतवादित्वं नाम ईदृशमिति ते वर्णयन्ति। एवमेव व्याघातः, पुनरुक्तदोषः इति एवं दोषाः वर्तन्ते। अतः वेदः, अनृतवादी वेदः कथं प्रमाणं भवितुमर्हति इति महान् पूर्वपक्षः तेषां वर्तते। प्रथमशताब्दे, क्रिस्तः प्रथमशताब्दे गौतममुनिना अयं प्रयासः कृतः वेदप्रामाण्य संरक्षणार्थं। कुतः अयं प्रयासः कृतः इति अस्माभिः आलोचनीयम्। तस्मिन् काले महान् अनर्थः आरब्धः अस्ति, प्रचालितः अस्ति। वेदप्रामाण्यं निराकर्तुं नास्तिकैः महान् यत्नः कृतः। ते अत्यन्तं तीव्रप्रयत्नं कृतवन्तः। ग्रन्थरूपेण तथा नास्ति,
वेदाः प्रमाणम् अनृतवादित्वं नास्ति। अयभोः पुत्रकामेष्टियागः कृतः, परन्तु तत्र कश्चन दोषः स्यात्। इदानीम् अस्माभिः किञ्चित् कार्यं क्रियते, किञ्चित् फलसम्पादनार्थं किञ्चित् कार्यं क्रियते। यदि तस्मिन् कार्ये यदि कश्चन विलोपः यदि स्यात् तर्हि फलं सिद्ध्यति वा? तत्र फिजिक्स्, केमिस्ट्री इत्यादि प्रयोगशालाः सन्ति। तत्र एकं सम्पादयितुं कश्चन प्रयत्नः कृतः, परन्तु तस्मिन् प्रयत्ने यदि कश्चन लोपः यदि प्राप्तः स्यात्, यत् अस्माभिः प्राप्तव्यं फलं प्राप्यते वा? न प्राप्यते। एवमेव भोः, यदि शास्त्रोक्तरूपेण यदि यागः निरूह्यते चेत् अवश्यं फलं लभ्यते। यत्र फलं न लभ्यते, न लब्धं, तत्र कश्चन विलोपः स्यात् इति अस्माभिः ऊहनीयम्। अयं लोकसिद्धः विषयः, इयं लोकरीतिः वर्तते। कुतः मया उक्तं, तदारभ्य वेद प्रामाण्य संरक्षणार्थम् अस्माकं पूर्वजैः गौतमादि ऋषिभिः महान् यत्नः कृतः। परन्तु नास्तिकैः एवं प्रयत्नः कृतः एव वर्तते। अनन्तरकाले प्रथमशताब्देभिः गौतम ऋषिभिः महान् प्रयासः कृतः। अनन्तरं द्वितीयशताब्दे कश्चन बौद्धः आगतः, दिङ्नागादिः बौद्धः आगतः, धर्मकीर्तिः, दिङ्नागः, एवं रीत्या बहून् ग्रन्थान् रचयामास। एवमेव पश्यन्तु, अस्माकं यदि शास्त्रचरित्रम् एकवारं दृश्यते चेत् दशमशताब्दपर्यन्तम् एवं चर्चाः, वाग्युद्धं सञ्जातमेव। यदा दशमशताब्दे उदयनाचार्याः जन्म लभन्तः, ईश्वरास्तित्वं निरूपितवन्तः, न्यायकुसुमाञ्जलिग्रन्थं रचितवन्तः, तदानीं प्रायशः अयं वितण्डवादः समाप्तः अस्ति। मध्ये अष्टमशताब्दे शङ्कराचार्याः जन्म स्वीकृत्य, साक्षात् शङ्करभगवत् परमशिवः शङ्कररूपेण अवतारं स्वीकृत्य, तदानीं प्रचालितः यः नास्तिकवादः अस्ति, वितण्डवादः यदस्ति, वेदप्रामाण्यं निराकर्तुं यावान् प्रयासः कृतः, तादृशः यः वादः अस्ति, तं वादं निराकर्तुं भाष्यरूपेण ब्रह्मसूत्राणाम्, उपनिषदां, गीतायाश्च भाष्यं रचयित्वा अद्वैतं स्थापितवन्तः। तत्र प्रथमतः नास्तिकवादं निराकृतवन्तः। तत्रापि वेदान्तः इत्युक्तौ अद्वैतवेदान्तः, वेदान्तः इत्युक्तावेव अद्वैतवेदान्तः, अद्वैतं सम्यक् स्थापितवन्तः। अतः अस्माकं सर्वेषां भारतीयानां शङ्करभगवत्पादाः अग्रगण्याः, पूजनीयाः, कदापि न विस्मर्तव्याः। यतः इदानीं वयं सर्वे एतस्यां स्थितौ यदि जीवामः तर्हि किं कारणं, कः प्रमाणं? शङ्करभगवत्पादा एव कारणं, ते एव प्रमाणं, ते एव निदानम्। इदानीं शङ्करभगवत्पादैः प्रतिपादितः यः मुख्यः सिद्धान्तः अस्ति, ब्रह्मसत्यं जगन्मिथ्या इति यः मुख्यः सिद्धान्तः अस्ति, किम् अद्वैतं वदति? अद्वैतशास्त्रं किं वदति? ब्रह्मैव सत्यं, ब्रह्मेतरः सर्वोऽपि पदार्थः अशाश्वतः, वस्तुतः असत्यः इति। इदानीम् अस्माभिः इदम् आलोचनीयम्। अयं प्रपञ्चः दृश्यते, प्रत्यक्षप्रमाणेन दृश्यते। अयं प्रपञ्चः दृश्यते, कथम् अप्रमाणम्, असत्यं,
मिथ्याभूतमिति कथं वक्तुं वयं प्रभवामः? द्वैतिनः एवमेव पूर्वपक्षं कुर्वन्ति। दृश्यमिदं सर्वम् इदं जगत् दृश्यं वर्तते। दृश्यं जगत् असत्यमिति भवान् कथं वक्तुं प्रभवति इति ते आक्षेपं कुर्वन्ति। तत्र अद्वैतशास्त्रम् एवं समाधानं वदति, अयि भोः, दृश्यत्वादेव इदं सर्वं जगत् मिथ्याभूतमिति। भवान् किं वदति? दृश्यं किल, प्रमाणं किल, सत्यं किल इति भवान् वदति, त्वं वदसि। समाधानं किं? दृश्यत्वादेव मिथ्याभूतमिति। तत्र अद्वैतसिद्धौ इदम् अनुमानं वर्तते, जगन्मिथ्या दृश्यत्वात् इति। जगन्मिथ्या व्यमतं मिथ्या दृश्यत्वात् जडत्वात् परिच्छिन्नत्वात्। व्यमतमित्युक्तौ जगत् स्वीकुर्मः। दृश्यत्वादेव जगतः मिथ्यात्वम् इति। इदानीम् अस्माभिः इदम् आलोचनीयम्। तत्र भवतु, तत्र एकं दृष्टान्तमपि ददति अद्वैतिनः। शुक्तिरूप्य दृष्टान्तः। शुक्तौ भ्रमेण यत् रजतभ्रमः जातः तदेव शुक्तिरूप्यम् इति उच्यते। तस्मिन् शुक्तिरूप्ये दृश्यत्वं वर्तते, मिथ्यात्वं वर्तते। अतः तेन दृष्टान्तेन जगति दृश्यत्वहेतुना मिथ्यात्वं साध्यते। इदानीम् अस्माभिः युक्तिपूर्वकं किञ्चित् आलोचनीयम्। युक्तिः अनुसन्धनीया। दृश्यत्वात् इदं जगत् मिथ्याभूतं कथं भवितुमर्हति? किञ्चित् आलोचयामः। दृश्यं नाम किम्? दृशा सम्बद्धम्। दृशा सम्बद्धम्। एकम् उदाहरणम् अहं दास्यामि। घटसंयुक्तं भूतलम् इति। घटसंयुक्तं भूतलम् इत्युक्तौ को अर्थः? घटसंयोगविशिष्टं भूतलम् इत्यर्थः। एवं किल? एवमेव दृश्यम् इत्युक्तौ दृशा सम्बद्धं दृश्यम्। इदं सर्वं जगत् दृश्यम् इत्युक्तौ दृशा सम्बद्धं। तस्मिन् पदे एव अस्ति। मया किञ्चित् अधिकतया किमपि नोच्यते। तस्मिन् पदे एव अस्ति। दृश्यम् इति पदे एव अस्ति। दृश्यं नाम दृशा सम्बद्धम् इति। दृक् नाम किम्? ज्ञानम् इत्यर्थः। नाम किम् आगतम्? ज्ञानेन सम्बद्धम् अयमर्थः आगतः। इदं सर्वं जगत् दृश्यम्, इदं सर्वं जगत् दृशा सम्बद्धं नाम ज्ञानेन सम्बद्धम् इति अर्थः आगतः। इदं तु अवश्यं भवद्भिः अङ्गीकर्तव्यम्। अत्र कापि विपरीतपत्तिः अस्ति वा? केषामपि विपरीतपत्त्या न भाव्यम्। दृशा सम्बद्धम् इदं सर्वं जगत् इति दृश्यम् इति पदस्यैव अर्थः। इदानीम् आलोचयामः। घटविशिष्टं भूतलम् इत्युक्तौ केन सम्बन्धेन विशिष्टम् इति प्रश्नः आगच्छति वा नागच्छति वा? घटविशिष्टं भूतलम् इति अहं वदामि, भवन्तः पृच्छेयुः। केन सम्बन्धेन घटविशिष्टं भूतलम् इति भवन्तः पृच्छन्ति। मया अवश्यं समाधानं वक्तव्यम्। केन सम्बन्धेन घटविशिष्टं भूतलम्? संयोगसम्बन्धेन घटविशिष्टं भूतलम् इति मया समाधानं वक्तव्यम्। एवमेव कपाले घटः अस्ति, तन्तुषु पटः अस्ति इति अहं वदामि, भवन्तः पृच्छन्ति। कपाले केन सम्बन्धेन घटः अस्ति, तन्तुषु केन सम्बन्धेन पटः अस्ति इति भवन्तः पृच्छन्ति। अवश्यं मया समाधानं वक्तव्यम्। मयि भारः अस्ति। यदा मया तन्तुषु पटः इति मया उक्तं,
తంతు సంబద్ధః పటః ఇతి, పటః నామ వస్త్రం, తంతు సంబద్ధః పటః ఇతి అథవా కపాల సంబద్ధः ఘటः ఇతి యదా మయా ఉక్తం భవద్భిः ప్రశ్నः క్రియతే వా న క్రియతే వా? కేన సహ సంబంధः కः? సంబద్ధం ఇతి భవద్భిः యదా ఉక్తం తదా భవంతः ప్రశ్నम् అవశ్యం కుర్వంతి, కः సంబంధः భోः? मयि भारः अस्ति इदानीं, कः सः सम्बन्धः इति पश्यन्तु। कः सम्बन्धः? कपालेन साकं घटस्य कः सम्बन्धः? समवायः सम्बन्धः। तन्तुभिः साकं पटस्य कः सम्बन्धः? समवायः सम्बन्धः। एवं सम्बद्धम् इत्युक्तौ कः सम्बन्धः इति प्रश्नः आगच्छति वा नागच्छति वा? अवश्यम् आगच्छति। एवमेव दृशा संबद्धं दृश्यम् इत्युक्तौ अवश्यं प्रश्नः आगच्छति, कः सम्बन्धः, सः कः? इदानीम् आलोचनीयम्। एतावत् पर्यन्तं द्वैतीभिरपि अवश्यम् अङ्गीकर्तव्यम्। एतावत् पर्यन्तं यत् मया प्रतिपादितं तत् द्वैतीभिरपि अवश्यम् अङ्गीकर्तव्यम्। यतः दृश्यमिति अद्वैतीभिरेव नोच्यते, द्वैतीभिरपि उच्यते, विशिष्टाद्वैतीभिरपि उच्यते, नास्तिकैरपि उच्यते, सामान्यजनैरपि उच्यते। इदं सर्वं जगत् दृश्यम् इति। सर्वैरपि अयमेव अर्थः वक्तव्यः, अन्यः अर्थः एव नास्ति। दृशा सम्बद्धम् इदं जगत् इति सर्वैरपि वक्तव्यम्। इदानीम् एतावत् पर्यन्तं तु सर्वैरपि अङ्गीकर्तव्यम् अस्ति। इदानीम् अस्माभिः आलोचनीयम्, कः सः सम्बन्धः? दृश्यस्य प्रपञ्चस्य कः सम्बन्धः इति प्रश्नः आगच्छति वा नागच्छति वा? अवश्यम् आगच्छति। इदानीं चर्चां कुर्मः। किं कोऽयं सम्बन्धः? ज्ञानेन साकं ज्ञानेन साकं विषयस्य घटादि प्रपञ्चस्य कः सम्बन्धः? कः सम्बन्धः भवितुमर्हति? भवन्तः वदन्तु, कः सम्बन्धः भवितुमर्हति? संयोगसम्बन्धः भवितुमर्हति वा? केऽपि नाङ्गीकुर्वन्ति। समवायसम्बन्धः भवितुमर्हति वा? केऽपि नाङ्गीकुर्वन्ति। ज्ञानस्य आत्मनश्च समवायः सम्बन्धः, ज्ञानस्य घटादिप्रपञ्चस्य तु समवायसम्बन्धः नास्ति। अन्ततः इदम् उक्तं स्यात्, कः सम्बन्धः? विषयतासम्बन्धः इति, विषयविषयीभावः इति वा, विषयतासम्बन्धः इति वा वक्तव्यम्। तत्र महान् विचारः कृतः अद्वैतसिद्धौ। विषयविषयीभावः सम्बन्धः भवद्भिः नैव निरूपयितुं शक्यते। किं नाम विषयत्वं? वदन्तु, किं नाम विषयत्वम्? अतः विषयतासम्बन्धः इति अयं पृथक् विचारः अस्ति। तदर्थम् अद्वैतसिद्धिग्रन्थः द्रष्टव्यः भवति। एवञ्च विषयविषयभावः सम्बन्धः नास्ति। कुतः विषयविषयभावः सम्बन्धः नास्ति? विषयत्वम् ईदृशमिति भवद्भिः निरूपयितुं निर्दुष्टं विषयत्वम् ईदृशमिति भवद्भिः नैव निरूपयितुं शक्यते। एवञ्च इदानीं कः सम्बन्धः अस्माभिः वक्तव्यः? चर्चा चलति इदानीं। कः सम्बन्धः? दृशा साकं, दृशा इत्युक्तौ ज्ञानेन साकं विषयस्य घटादिप्रपञ्चस्य कः सम्बन्धः? कः सम्बन्धः इत्युक्तौ आध्यासिक तादात्म्यसम्बन्ध एव वक्तव्यः। अन्या गतिरेव नास्ति, गत्यन्तरमेव नास्ति। ज्ञानेन साकं विषयस्य कः सम्बन्धः इत्युक्तौ आध्यासिक तादात्म्यमेव सम्बन्धः। यथा रज्जुसर्पभ्रान्तिः लोके दृश्यते, रज्ज्वा साकं सर्पस्य सम्बन्धः अस्ति वा न वा? नास्ति उच्यते वा? नैव वक्तुं शक्यते। रज्जौ सर्पभ्रान्तिः जाता, कश्चन पुरुषः बिभेति, तत्र सर्पः अस्ति इति वक्तुं शक्यते वा? अयं सर्पः सत्पदार्थः इति वक्तुं शक्यते वा अथवा असत्पदार्थः इति वक्तुं शक्यते वा? आलोचयन्तु भवन्तः।
यदि सत्पदार्थः सत्पदार्थः इत्युक्तौ सत्यपदार्थः इति अयं सर्पः रज्ज्वां यः सर्पः अस्माभिः अनुभूयते सः सर्पः किं सत्यसर्पः अरण्यस्थः यादृशः सर्पः स एव सत्यसर्पो वा अयं सत्पदार्थो वा यदि सत्यपदार्थः स्यात् किञ्चित् कालानन्तरम् आप्तपुरुषः आगत्य अयि भोः भयं मास्तु भीतिर्मास्तु अयं सर्पः नास्ति रज्जुः इयं यदि सः वदति चेत् तदानीं तत्र सर्पः अस्ति वा कुत्र गतः अयं सत्यपदार्थः इति वक्तुं शक्यते वा एकवारम् आलोचयन्तु नैव वक्तुं शक्यते भवतु अयम् असत्यपदार्थः इति वक्तुं शक्यते वा इदम् आलोचयामः असत्यपदार्थः यदि असत्यपदार्थः चेत् तर्हि भयं कुतो जातम् भयं जायते वा असत्यपदार्थं दृष्ट्वा अपि भयं जायते वा वन्ध्यापुत्रं दृष्ट्वा मम भीतिर्जाता इति वक्तुं शक्यते वा वन्ध्यापुत्रं दृष्ट्वा मम भीतिर्जाता इति वक्तुं शक्यते वा अरे वन्ध्यापुत्र एव नास्ति वन्ध्यापुत्र एव असन् पदार्थः तं दृष्ट्वा भीतिः कथं जायते अतः असत्पदार्थं दृष्ट्वापि भीतिर्न जायते यदि अयं रज्जुसर्पः असत्पदार्थश्चेत् भीतिः कथं जायते जायते भीतिः अत्र यदा सर्पभ्रान्तिः जाता अयं बिभेति स्वेदः जायते कम्पते एतादृशगुणाः जाताश्चेत् तत्र सर्पः अस्ति इति वक्तव्यं वा न वक्तव्यं वा वक्तव्यम् असत्यपदार्थः इति नैव वक्तुं शक्यते सत्यपदार्थः इति वक्तुमपि नैव शक्यते सत्यपदार्थश्चेत् किञ्चित् कालानन्तरं कुत्र गतः अयं सर्पः सत्यपदार्थः इति नैव वक्तुं शक्यते असत्यपदार्थः इत्यपि नैव वक्तुं शक्यते असत्यपदार्थश्चेत् भीतिः कथं जाता अतः अयम् अद्वैतिः किमुच्यते अयं सर्पः अद्वैतिः न सर्वैरपि किमुच्यते अयं सर्पः सद्रूपः नास्ति असद्रूपः नास्ति सदसद् विलक्षणः इति वदति तदेव मिथ्यात्वं नाम सदसद् विलक्षणत्वमेव मिथ्यात्वं मिथ्यात्वं नाम अपरं किञ्चित् नास्ति अद्वैतसिद्धौ इदमेव प्रथममिथ्यात्वरूपेण निरूपितमस्ति सदसद् विलक्षणत्वमिति रज्जुसर्पः सदसद् विलक्षणः इति वक्तव्यं वा न वक्तव्यं वा कश्चन नूतनः सर्पः तत्र उत्पन्नः पश्यन्तु तत्र अरण्यस्थः सर्पः अयम् इति वक्तुं शक्यते वा अयं सर्पः इदानीं यः सर्पः भ्रमेण अस्माभिः अनुभूयते अयम् अरण्यस्थः सत्यसर्पः इति वक्तुं शक्यते वा अरण्यस्थसर्पः चेत् तर्हि कथं द्रष्टुं शक्यते अरण्यमत्र अस्ति वा अरण्यमेव नास्ति इत्युक्तौ अरण्यस्य सर्पः अत्र अस्ति वा अतः अयं सर्पः कश्चन उत्पन्नः तत्र अद्वैत प्रक्रिया अन्यादृशी अस्ति तत्र बहवः प्रश्नाः भवेयुः परन्तु प्रक्रिया ज्ञातव्या तत्र किं वदन्ति अद्वैतिनः सत्यसर्प उत्पत्त्यर्थं सामग्री अन्या असत्यसर्प उत्पत्त्यर्थं सामग्री अन्या सैव सामग्री अविद्या सामग्री इति अद्वैतिनः वर्णयन्ति एवञ्च मया किम् उक्तम् अयं सर्पः नूतनतया उत्पन्नः सद्रूपः नास्ति सद्रूपः नास्ति सदसद्विलक्षणः मिथ्याभूतः अयमेव अनिर्वचनीयः इति सिद्धान्तः अनिर्वचनीयः अयं सर्पः इति तादृश रज्जु सर्पवत् अयं प्रपञ्चः अपि पश्यन्तु रज्जुवा साकं सर्पस्य कः सम्बन्धः इत्युक्तौ कं सम्बन्धं वर्णयन्ति भवन्तः वदन्तु
आध्यासिक तादात्म्य संबंधः। रज्ज्वाम् अयं सर्पः अध्यस्तः। अध्यासः, अध्यासो नाम भ्रमः इति। तत्र रज्ज्वाम् अयं यथा रज्ज्वाम् अयं सर्पः अध्यस्तः एवमेव ज्ञानस्वरूपे ब्रह्मणि अयं सर्वोऽपि प्रपञ्चः अध्यस्तः इति सिद्धान्तः। मया किमुक्तम् इतः प्राक्? ज्ञानेन साकं प्रपञ्चस्य कः सम्बन्धः इत्युक्तौ कः सम्बन्धः? आध्यासिक तादात्म्य सम्बन्धः एव। अन्यः सम्बन्धः नैव घटयितुं शक्यते। अन्यः सम्बन्धः नैव घटयितुं शक्यते इत्युक्तौ अन्ततः अयमेव सम्बन्धः आगतः। मम आग्रहः नास्ति आध्यासिक तादात्म्य सम्बन्धः एव ज्ञानविषययोः इति मम आग्रहः नास्ति। भवन्तः वदन्तु कञ्चन सम्बन्धम्, अहं शृणोमि। भवद्भिः मया च यदा कश्चन सत्यसम्बन्धः, यदि ज्ञानस्य विषयस्य च सत्यसम्बन्धः चेत् तर्हि विषयः सत्यः इति मयापि अङ्गीक्रियते। मिथ्या नास्ति, सत्य एव इति मया वक्तुम् अहमपि अङ्गीकरोमि। सत्यसम्बन्ध एव यथा घटभूतलयोः सत्यसम्बन्धः मया भवद्भिः प्रतिपादितः, एवं ज्ञानस्य विषयस्य च कस्य दृश्यम् इत्युक्तौ तदेव स एव अर्थः किल। दृशा सम्बद्धः इत्येव अर्थः किल। दृक् नाम ज्ञानं, ज्ञानस्य विषयस्य च कः सम्बन्धः इति भवतां हस्ते एव निक्षिप्तं मया। कः सम्बन्धः इति वर्णयन्तु। यदि सत्यसम्बन्धः इति भवन्तः वर्णयितुं यदि भवन्तः यदि प्रभवन्ति तर्हि अहम् अङ्गीकरोमि। अरे सत्यसम्बन्धः, ज्ञानविषययोः सत्यसम्बन्धः, अतः विषयः सत्य एव, विषयः नाम प्रपञ्चः, प्रपञ्चः सत्य एव इति अहम् अङ्गीकुर्याम्। परन्तु कः सम्बन्धः इति भवद्भिरेव वक्तुं नैव पारितम्। ईदृशः सत्यसम्बन्धः इति भवद्भिः वक्तुं नैव पारितम्। अन्ततः कः सम्बन्धः? अवश्यं कश्चन सम्बन्धस्तु अवश्यम् अङ्गीकर्तव्यो वा न वा? अवश्यं कश्चन सम्बन्धः अङ्गीकर्तव्यः ज्ञानविषययोः। सः सम्बन्धः कः? सत्यसम्बन्धः कोऽपि नास्ति चेत् अन्ततः असत्यसम्बन्धः एव अङ्गीकर्तव्यः। स एव असत्यसम्बन्धः आध्यासिक तादात्म्य सम्बन्धः। यथा रज्जुसर्पयोः आध्यासिक तादात्म्य सम्बन्धः रज्ज्वां सर्पः अध्यस्तः इति यथा भवन्तः वदन्ति, एवमेव ज्ञानस्य विषयस्य च आध्यासिक तादात्म्य सम्बन्धः नाम ज्ञानात्मके ब्रह्मणि इदं सर्वं जगत् अध्यस्तम्। अध्यस्तम् इत्युक्तौ सत्यमिति कैरपि वक्तुं शक्यते वा? अध्यस्तम् उक्तावेव सः अर्थः मिथ्या असत्यमित्यर्थः। अध्यस्तं सर्वमपि सर्वदा असत्यमेव भवति, सत्यं कदापि न भवति। परोऽपि द्वैती अपि अध्यस्तं सत्यं भवतु इति वक्तुं पारयित्वा यतः युक्तिमान् सोऽपि तथा वक्तुं नैव पारयति। यदा अध्यस्तमिदं जगत् इति उक्तं तादृश अध्यस्तं जगत् किं रूपं भवितुमर्हति? मिथ्याभूतमेव भवितुमर्हति। अत एव शङ्करभगवत्पादैः अधातो ब्रह्मजिज्ञासा इति सूत्रव्याख्यानावसरे पीठिकायाम् उपोद्घाते अध्यासभाष्यं रचितवन्तः। कः सन्दर्भः इति बहवः पृच्छेयुः। अधातो ब्रह्मजिज्ञासा इत्युक्तौ अधपदस्य को अर्थः, अतः पदस्य को अर्थः, ब्रह्मजिज्ञासा पदस्य को अर्थः, सः वक्तव्यः। तम् अर्थं प्रथमतः त्यक्त्वा कुतः अध्यासः निरूपितः इति बहवः पृच्छन्ति। अयमेव सन्दर्भः। इदं दृश्यमानं सर्वं जगत् अध्यस्तमिति कृत्वा अध्यासः अवश्यं निरूपणीयः। अध्यासो नाम कः इति तत्र
लक्षणं सामान्यतः लक्षणं तु अतस्मिन् तद्बुद्धिरित्यवोचाम इति उक्तवन्तः शङ्करभगवत्पादाः। अतस्मिन् तद्बुद्धिरिति तदेव अध्यासो नाम। उदाहरणं पश्यन्तु, रज्ज्वां सर्प एव उदाहरणं। तदभाववति तद्बुद्धिः। वस्तुतः रज्ज्वां सर्पः अस्ति वा? सर्पाभाववती रज्ज्वा, सर्पाभाववत्यां रज्ज्वां सर्पबुद्धिः। अतस्मिन् तद्बुद्धिः स एव अध्यासः इति शङ्करभगवत्पादाः निरूपितवन्तः। सामान्यलक्षणम् इति अध्यासस्य। विशेषलक्षणं स्मृतिरूपः परत्र पूर्वदृष्टावभासः अध्यासः इति अध्यासलक्षणम् उक्तवन्तः। बहु सम्यक् ज्ञातव्यं। तत्र अर्धाध्यासः ज्ञानाध्यासः इति, अर्थस्य अध्यासः ज्ञानस्य अध्यासः इति अर्धाध्यासः अत्यन्तं प्रसिद्धः। एवं ज्ञानाध्यासः तत्र किमस्ति? स्मृतिरूपः। स्मृतेः रूपमिव रूपं यस्य सः। स्मृतिर्नामक तत्र द्विधा व्युत्पत्तिः। स्मर्यते इति स्मृतिः इति एका व्युत्पत्तिः, कर्मणि व्युत्पत्तिः। स्मर्यते इति स्मृतिः इति स्मृधातोः यः तिन् प्रत्ययः दृश्यते, कर्मणि तिन् प्रत्ययः इति अस्माभिः भावनीयः। नाम स्मृतिः इत्युक्तौ स्मर्तव्यः इति अर्थः। स्मर्यमाणः, स्मर्तव्यः इति नास्ति, स्मर्यमाणः इति अर्थः। एवञ्च स्मृतेः रूपमिव रूपम्। इदानीं पश्यन्तु, रज्ज्वां सर्पभ्रान्तिः जाता। तत्र इदानीं कुतः सर्पभ्रान्तिः जाता? सर्पः अनेन ज्ञायते। स्मर्यमाणः सत्यसर्पः, अरण्यस्थसर्पः। स्मर्यमाणस्य अरण्यस्थसर्पस्य रूपमिव रूपं यस्य सः, अस्य असत्यसर्पस्य। तस्य सत्यसर्पस्य यादृशं रूपं तादृशं रूपम् अस्याप्यस्ति। स एव स्मृतिरूपः इत्यर्थः। अनन्तरं ज्ञानाध्यासपक्षे स्मृतिपदस्य स्मृतिरेव अर्थः, ज्ञानमर्थः, ज्ञानाध्यासः इति वर्णयति। एवञ्च अध्यासभाष्ये शङ्करभगवत्पादाः तत्रापि ब्रह्मजिज्ञासाधिकरणे प्रथमाधिकरणे एतान् विषयान् निरूपितवन्तः। समयः अत्यन्तं लघु समयः अस्ति इति भावयामि। एवं वा? इतोपि किञ्चित् वक्तुं शक्यते वा? श्रीधर महाभागः। 5 minutes? ओके, अवश्यं। तत्र भवन्तः सर्वे जानन्ति, आर्याम्बा शिवगुरोः तपः फलं पुण्यफलं शङ्करभगवत्पादाः केवलं 32 वर्षाणि आयुर्दायः। तस्मिन् समये कियत् कार्यं? 500 वर्षपर्यन्तं यदि कश्चन जीवति, तस्मिन् समये यत् कर्तुं शक्यते तादृशं कार्यं 32 वर्षकाले एते महानुभावाः कृतवन्तः। तत्र कति स्तोत्राणि, कति विवेकचूडामण्यादयः स्वतन्त्रग्रन्थाः, कियन्ति भाष्याणि। तत्र यदा शङ्करभगवत्पादाः सन्न्यासाश्रमं स्वीकर्तुं यतितवन्तः, यतः कर्मभिः मोक्षः नैव लभ्यते इति परमसिद्धान्तः। तर्हि यदि कर्मभिः मोक्षः नैव लभ्यते, तर्हि कर्माणि
किमर्थं वेदैरेव उक्तानि इत्युक्तौ अवश्यं विहितकर्माणि अस्माभिः अनुष्ठेयान्येव। किमर्थम् इत्युक्तौ योग्यता सम्पादन। पश्यन्तु, मोक्षसम्पादनार्थमपि काचन योग्यता आवश्यकी। लोके किञ्चित् कार्यं किञ्चित् फलं लब्धव्यं, तदर्थं किञ्चित् कार्यं कर्तव्यं, तदर्थं काचन योग्यता आवश्यकी। इदानीम् इस्रो मध्ये बहूनि कार्याणि क्रियन्ते, तत्र सर्वे कर्तुं प्रभवन्ति वा? कैश्चिदेव शास्त्रज्ञैः तत् कार्यं कर्तुं शक्यते, तत्र योग्यता येषामस्ति ते एव तत् कार्यं कर्तुं प्रभवन्ति। एवमेव मोक्षो नाम अत्यन्तं परमनिःश्रेयसं फलं, यस्मात् अधिकं फलं किमपि नास्ति। तत्प्राप्तये अपि काचन योग्यता आवश्यकी। शङ्करभगवत्पादाः किम् उक्तवन्तः? तत्र कर्मभिः कर्मसन्न्यासः अवश्यं कर्तव्यः इति सन्न्यासाश्रमं स्वीकर्तुम् उद्युक्तवन्तः। तदानीं माता नाङ्गीकरोति। गृहस्थाश्रमं स्वीकुरु, पितृऋणम् अपाकरणार्थं तत्र यत्नं कुरु, एवं रीत्या माता वदति। तदानीं शङ्करविजये सः शङ्करभगवत्पादाः वदन्ति, कति नाम सुताः न लालिताः, कति वा नेह वधूरभुञ्जिः, क्वनु ते क्वचताः क्व वा वयं भवसङ्गः खलु पान्थसङ्गमः। मातः पूर्वेषु जन्मसु कति सुताः मम आसन्, कति सुताः मया लालिताः, कति भार्याः मया अनुभुक्ताः, ताभिः साकं क्रीडितं मया पूर्वजन्मसु। इदानीं ते सर्वे शोचनीया वा? वियोगः जातः इति नास्ति। अयं भवसङ्गः संसारसम्बन्धः कीदृशः इत्युक्तौ पान्थसङ्गमः। तत्र एकस्मिन् यदि वयम् अटनार्थं गच्छामः, पथिकाः तैः साकं मेलनं भवति, केवलं तावत्कालपर्यन्तं तेषां सङ्गमनम् अनन्तरं विस्मरामः। एवमेव अयं भवसम्बन्धोऽपि तादृशः इति सम्यक्, नाम संसारस्य स्थितिः कीदृशी इति सम्यक् वर्णयन्ति। एवं गोविन्द भगवत्पाद पूज्यानां सकाशे सन्न्यासाश्रमं स्वीकृतवन्तः। यदा सन्न्यासाश्रमं स्वीकर्तुं तत्र एते महानुभावाः गतवन्तः, तदानीं कस्त्वं भोः इति, भोः समापयामि भोः, कस्त्वं भोः इति ते गुरवः पृच्छन्ति। तदानीं ते वदन्ति, स्वामिन्नहं न पृथिवी न जलं न तेजो न स्पर्शनो न गगनं न च तद्गुणा वा, नापीन्द्रियाण्यपि तु विद्धि ततोऽवशिष्टो यः केवलोऽस्ति परमः स शिवोऽहमस्मि। शङ्करभगवत्पादाः नाम सन्न्यासाश्रम स्वीकारार्थमपि काचन योग्यता आवश्यकी। सर्वैरपि सन्न्यासाश्रमार्थं यत्नः नैव कर्तव्यः, योग्यता आवश्यकी। तत्र अस्माभिः प्रथमतः सन्न्यासः इत्युक्तौ कर्मसन्न्यासः, आदावेव कर्मसन्न्यासार्थं नैव गन्तव्यम्। तत्र योग्यता आवश्यकी। प्रथमतः अस्माभिः निर्दिष्टानि कर्माणि कर्तव्यान्येव। चित्तशुद्धिरेव प्रथमयोग्यता, तादृशयोग्यता सम्पादनीया। तत्र भगवत्पादैः, गोविन्दभगवत्पादैः यदा पृष्टं कस्त्वमिति, तदानीं भगवत्पादाः, शङ्करभगवत्पादाः वदन्ति, स्वामिन् अहं पञ्चभूतेषु
एकमपि भूतपदार्थः अहं नास्मि, न पृथिवी न जलं न तेजः न वायुः न गगनम्, इन्द्रियाण्यपि अहं नासम्। तेभ्यः सर्वेभ्यः देहेन्द्रियादिभ्यः भिन्नः यः अवशिष्टः केवलः यः अस्ति, किमपि नास्ति केवलः, अहं केवलः अस्मि। अहं यः केवलोऽस्ति परमः स शिवोऽहमस्मि, अहं शिवः, शिवस्वरूपः इति समाधानम् उक्तवन्तः। तदानीं गोविन्दभगवत्पादाः सन्तुष्टवन्तः, सन्न्यासाश्रमं दत्तवन्तः। एते विषयाः सन्ति। अतः सर्वे अपि, अन्ते इदं वदामि, सर्वे वयं परमात्मस्वरूपः, शुद्धचैतन्यस्वरूपः। शुद्धचैतन्यस्य यदा उपाधिसम्बन्धः आगतः, देहेन्द्रियादि उपाधिसम्बन्धः आगतः, तदानीं चैतन्यं चैतन्यवत् नानुभूतं, किन्तु तत्र जीवत्वभ्रान्तिः जाता। एतादृशजीवत्वभ्रान्तिम् अपाकर्तुम् अस्माभिः किं कर्तव्यम्? उपाधि विमोकः कर्तव्यः। देहेन्द्रियादिभिः सम्बन्धः त्यक्तव्यः। कथं त्यागः भवति इत्युक्तौ केवलं ज्ञानेनैव अस्माभिः क्रमेण यतनीयं भवति। क्रमेण कर्मसन्न्यासः इत्युक्तौ साक्षात् सर्वकर्मणां सन्न्यासः इदानीम् अस्माभिः नैव वक्तुं शक्यते। किञ्चित् दुराशा, अत्याशा त्यक्तुं शक्यते वा न वा? असत्यभाषणं कर्तुं शक्यते वा न शक्यते वा? मातापित्रोः पूजनं कर्तुं शक्यते वा न शक्यते वा? अतिथिपूजनं कर्तुं शक्यते वा न शक्यते वा? एतादृश कर्माणि, दुष्टकर्माणि त्यक्त्वा यदि सत्यकर्माणि यदि वयम् आचरामः, तदानीं क्रमशः चित्तशुद्धिः प्राप्यते, चित्तसंशुद्धिः प्राप्यते, नैर्मल्यं प्राप्यते, मालिन्यम् अपगच्छति। क्रमशः भगवतः ऐक्यसम्पादनार्थं, जीवब्रह्मैक्यसम्पादनार्थं मार्गः सुगमः भवति इति उक्त्वा शङ्करभगवत्पादैः निरूपितः भाष्येषु यः मार्गः, तं सूक्ष्मरूपेण अहम् उक्त्वा अत्र विरमामि। पुनरेकवारं इण्डिका अधिकारिणां सर्वेषां कृते हार्दान् धन्यवादान् समर्पयामि। अयं महान् अवकाशः मत्कृते प्रदत्तः इति अत्र मया विरम्यते। स्वस्ति, प्रणामः। Thank you, Professor Sribal Subramanian ji, for a very deeply insightful and enriching address. Thank you. We are very grateful to you for taking time. I request Professor Nagaraj ji for an English summary of process. Thank you, Professor Sribal Subramanian garu. That was a very deep and rigorous talk. The first part of the talk was covering the historical conditions during which Shankaracharya took his birth. But later it switched into a rigorous discussion about the theory of Advaita Vedanta. And after discussing those theoretical aspects, Professor Acharya shifted to two incidents in the life of Shankaracharya as per the Shankara Vijaya. One incident is the conversation between Shankaracharya and his mother, and the next incident is the conversation between Shankaracharya and his Guru Govinda Bhagavat. So let us now see what was the theoretical discussion that was actually being done. He, in the beginning, while discussing the historical conditions in which Shankara took birth also, was using the word Mahan Purva Paksha.
Actually, that is the beauty of our Vedic tradition of Vada and Shastrartha. Even if there is a counter argument from the other side, we respectfully mention that as a great Purva Paksha. It's a great counter argument. And how we counter that counter argument is the whole point. He was mentioning that the Bauddhas, like Dignaga and Dharmakirti and others, brought wonderful Purva Pakshas, counter arguments, and that was to be countered later. And he mentions that Udayanacharya did his own kind of counter argument, but Shankara's counter argument is it went in a totally different path. And then while discussing the position taken by Vaitis with regard to there are various statements of Advaita Vedanta. One of them is Brahma Satyam Jagan Mithya. And taking that Jagan Mithya statement, the Dvaitavadins bring an argument. Acharya's whole talk was focused on that particular position taken by the Dvaita Vedantins. Taking the meaning of Mithya as Asatya, how can anything that is seen, that is visible, can be untrue? That is the whole starting point of the argument. Then Acharya was arguing that, okay, you are saying that it is something seen, it is something visible, it is something perceived. Okay, tell me, what is the relation between an object that is seen and the sight, seeing activity? So what is the relation between sight and the seen was the whole discussion. And he was giving various alternatives for that relationship. What can be the relationship? In Nyaya, there is a classification of relationships into two categories, Samyoga Sambandha and Samavaya Sambandha. Samyoga Sambandha is an alienable relationship in which the related objects can be separated from each other. There is another relationship which is inalienable relationship in which the two related objects cannot be separated from each other. For example, the color in a liquid. The color and the liquid are inseparable from each other. This is called Samavaya Sambandha. The liquid inside a cup, these two are separatable. The liquid inside the cup can be separated from the cup. That is Samyoga Sambandha. Acharya was bringing all these alternative relationships. Sight and the seen, are they related in a Samyoga Sambandha? Are they like the liquid inside a cup? Or are they related like in a Samavaya Sambandha? Usual example in Nyaya that is given for Samavaya Sambandha is the relationship between the thread and the cloth. So is it something like a thread and the cloth relationship? Sight and the seen object, are they inseparably, inseparably, are they related? Obviously, people wouldn't say that sight, the activity of sight, and the seeing are neither in a Samyoga Sambandha nor in a Samavaya Sambandha. Then, through that logic, Acharya takes it to the question of then what is that relationship? Can you say what is that relationship? Because you are not in a position to decide what is that relationship. Okay, let us take another option. Is it a Vishaya-Vishayi relationship? Is it a topic and topicable relationship? This word I am coining, topic and topicable relationship. So is it something like that? It is a thing and that is seen as thing. Is that is the relationship? No. After analyzing that even Vishaya Vishayi Sambandha, sight is
the Vishaya and the seen object is the Vishayi, even this, no one with the common sense would agree. So even this is ruled out. Then what is the relationship between the seen and the sight? What is the relationship? Then he finally concludes that this is a relationship of the idea of seeing over the seen object. This putting the idea of something over something else, putting the knowledge of something over known object is given the name adhyasa. So there is a relationship of adhyasita between sight and the seeing. So he then goes to the sources, to the references where Shankara Bhagavatpada in the Pitika Bhaga of Brahma Sutra Bhashya for the very first sutra itself, he comes up with the idea of adhyasa and he defines what is adhyasa. Actually, how are you able to perceive things? You are perceiving things because you have an idea of a thing, you have an idea of the object, and you are putting your idea of the object on the object that you are perceiving. So this is happening in every moment. Every object that we are perceiving, it is happening because of this only. And probably there is a function of smriti there. What is smriti? Even smriti is meticulously classified into several different varieties. And there is a role of smriti is memory. So if there is a memory, function of memory there in perceiving the objects, what kind of memory? Do you know the object earlier? Is it that kind of a memory? Or do you have a memory of an idea of an object? Then you are perceiving that to be that object. So this process of putting your idea of that object on the object that is perceived is the whole process of perception. All perception is happening only this way. So because the whole Jagat, the world is also perceived, it is perceivable, and because any perception is the putting the idea of perception on the perceived object, Jagat is something like he takes the example of, we have two different famous examples in the Advaita Vedanta discussions. They are the shell and the silver and the rope and the snake examples. Taking the rope and the snake example, he brings up the question of whether the snake that is perceived in a rope is true or not true. And he goes to the argument that if it is completely untrue, why are you afraid of that? When you are afraid of the snake, then at the moment of being afraid, at least at the moment of being afraid, it was true for you. But it is ultimately untrue because it is not a snake at all, it is a rope. So it has both the qualities of being true and untrue. So this idea, this kind of knowledge of things being true and untrue at the same time, that is called sadasad vilakshanatva. So that is the view of Jagat. Jagat is actually, it is neither true nor untrue because everything that is perceived, all perceived objects are perceived or true only at the moment of perception. Ultimately, they could be something different. At the ultimate analysis, they could be something different. So, taking this argument, he argues that because of the process of perception itself making everything that is perceived to be true and untrue at the same time, so the simultaneity of being true and untrue, being existing and non-existing at the same time, that is mithya. Mithyatva is not being true or not being existing. It is the simultaneity of
being true and untrue at the same time because of adhyasa, because of passing on the idea of perception on the perceived object. Bringing this argument, he shows how rigorously and meticulously this process was established through works like Advaita Siddhi, following the process that is given by Shankara Bhagavad in the Sutra Bhashya. And then he goes on to the life of Shankaracharya, where there are wonderful questions and answers. When his mother was suggesting to him, actually, these books like Shankara Vijaya, they are written in such a way that both the characters talk very logically. The mother is also saying, because you have runas to be redeemed, you have to follow Grihastha only. Then, as a counter argument, Shankara says, okay, then I already in my previous births also, I had my children, my wives, and everyone. So, where are they now? Uh, should I weep because now they are all gone? So, because my weeping now does not make sense at all, it shows that my relationship with everyone is just like the relationship with a co-traveler. And then in another situation in Shankara's life, in Shankara Vijaya, Acharya was showing how during his answers to Govinda Bhagavad, already it is indicated that he has got enough qualification to become a sannyasi. And at that point, Acharya was taking a very long time and was saying it's not easy to have such a knowledge. And so not everyone can become a sannyasi, true sannyasi. And he was showing how Shankara Bhagavad already had the qualification of being a true sannyasi, because when the Guru asked who you are, his answer was already showing that when we remove everything from I am not this, I am not this, whatever remains, that remainder is mine. The only thing that remains is mine. That is Shiva, was the answer given. So from that it appears, it becomes very clear that Shankara was already qualified to become a true sannyasi. And Acharya is saying that it is not easy for everyone to become that kind of a sannyasi. And then he was saying that there are so many other aspects that I would like to cover, but because of paucity of time, I am not able to cover. And then Acharya stopped his talk. Thank you. Thank you very much, Nagaraj, for giving such a robust and detailed English summary. And thank you again to Professor Sripada Garu for such a very enriching, very insightful lecture. Thank you very much.